நாராயணா கிலகுரு பகவன் நமஸ்தே நாராயணியம் தசகம் 39 மதுரையில் யோகமாயா பிராதுர்பாவவும் கோகுலத்தில் putra ஜன்மோत्सவவ பவண்டமயமுத்வஹன் யதுகுலோத்வஹோนิசரன் ததஷககனோச்சல ஜலபராம் களிண்டாத்மஜ ञ्जयः स पुनरेन्द्रजालोदिदो जलौह इव तत्क्षणाद् प्रबद आययौ प्रसुप्तपशुपालिकाम् पशुपालिकाम् अपावृतकवाडिकाम् पशुपवाडिकामाविश पवन्दमयमर्पय प्रसव तल्पगे वहन् कबडकन्यकाम् सुपुरमागदो वेगदः तदस्त्वदनुजार वर्षभिद निद्र निवेदिद वार्तिमान् विमुक्त चिकिरोत्करः तुरिदमापदन् भोजराड् अदुष्टैव दृष्टवान् भगिनिकाकरे कन्यकाम् ध्रुवं कबडशालिनो मधुहरस्य माया भवेद् असाविधि किशोरिकाम् भगिनिकाकरालिङ्गिता दिभो मृणालि कामाक्षिपन् अयं त्वदनुजामझाम् उपलपट्टगे पिष्टवान् ततो भवतु उपासको छडिदि मृत्युपाशादिव प्रमुच्यतरसैव सा समधिरूढरूपान्तरा अगस्तलमजग्मुषी निगस दष्ट बागु स्फुरन् महायुधमहो गदा किल विहाय सा विद्युते मेदिनि विष्ठविनोदिनि नर्दनुदे गिरिवर वीद्यशिरोदिनि वासिनि विष्णुविलासिनि जिष्णुनुदे भगवदि हे शिदिखण्डकुडुम्बिनि भूरि कुडुम्बिनि भूरि कृते भजय जय हे महिषासुरमर्दिनि रम्यगपर्दिनि शैलसुदे मु मया विनिस्पृष्टया बभूवदन्दटः क्वज निद्यतां ते हिरम् इति त्वदनुजा विभो गलमुदीर्य तं जग्मुषी मरुद्गणपणायिता उविज प्रगे वचनमीरिता पछा, बुभुजा प्रमुगदानवामानिनः भवन्निदय काम्यया जगदि बभ्रमुर्निर्भयाः कुमारकविमारकाः हिमिव दुष्करं निष्कृपैः तदप्पशुभमन्दिरे त्वयि मुकुन्द नन्दप्रिया प्रसूदि शयने शये युदधि किञ्चिदञ्जल्पदे जनैः तनय सम्भवे गोषिदे मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम् अहो गनु यशोदया नवकलाय चेदोहरम् भवन्दमलमन्दिके प्रदभमाभिबन्द्यादृशा पुनस्तनबरं निजम् सबदि पाय जगदि पुण्यवन्दोदि भवत्कुशलकाम्यया सदलु नन्दगोपस्तदा प्रमोदबर सङ्कुलो द्विजकुलाय किं न ददाद् तदैव पशुपालकाः किमुन मङ्गलम् ते निरे जगत् हृदय पाहि माम् आमया गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरे कृष्णा गुर्वायुरप्पा नारायण नारायण नारायण